प्रियाय स्वसमे दुधे विश्वधः सोमवृष्णियं भवावाजस्य संहते सद्यो जातं प्रबध्यामि सद्यो जाताय वै नमो नमः भवे भवे नाति भवे भवोस्त्ववान् भवोद्भवाय नमः नन्दिकेश्वर स्वामिने नमः इति क्षीरस्नानान् समर्पयामि। ॐ दधिक्रावन्नो अकारशं जिष्णोरस्वस्य वाजिनः सुरभिनो मुखाकरत् प्रणा आयोगं शधारुषत् दध्नेना स्नपयामि। वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमो कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमः मनोन्मनाय नमः। शुक्रमसीति शुक्रमसि ज्योतिरसि तेजोसि देवो वः सवितोत्पुना त्वक्षित्रेण पवित्रेण मसो सूर्यस्य रश्मिभिः आध्येना स्नपयामि। अघोरेभ्यो तघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। आज्यमी मधुवाधारुधायते इति मधुः मधुक्षरन्ति सिन्धवः माद्वीर्णसन्तोषति मधुनक्थमधोषसि मधुमत्पार्थिवगुम्रजः मधुद्यौरस्तु न पिता मधुमान्नो वनस्पतिर्मधुमागुमस्तु सूर्यः माद्वीर्गावो भुवन्तु नः मधुना स्नपयामीं तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। स्वादुपवस्व दिव्याय जन्मने स्वाधुरिन्द्राय सुभवेतु नाम्ने स्वाधुर्मित्राय वरुणाय वायवे बृहस्पतये मधुमागुमदाभ्यः ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो। नीर्या अफला पुष्पायास्य पुष्पिनीः बृहस्पतिप्रसूता स्थानो मुञ्चन्त्वगुंहसः फलोदकस्नानं समर्पयामि। ॐ शान्तिः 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 सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपाद स भूमिन् विश्वतो वृत्वा अच्छतिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भव्यं वृथामृतत्वस्येषानः यथन्नेनातिरोहति वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तव सस्वभारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन् यदास्ते धाता पुरस्ताद्यमुदा जहार शक्रप्रविद्वान् प्रतिशस्त्रशस्त्रः त्वमेवं विद्वानमृतैः पृथिवीरसाच्य विश्वकर्मणः समवर्तथादि तस्य त्वष्टा विदधद्रूपमेधि तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णं तपसत्फरस्तात् त्वमेवं विद्वानमृतैः भवति नान्यपन्था विद्यते जनाय प्रजापतिशरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेदतः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनेन्दः देवा अग्रे तद्ब्रुवन्युस्त्वैवं ब्राह्मणो विद्यात् तस्तदेवा सन्वशे रीष्यति प्रवटेन् रीष्यते लक्ष्मीश्च पत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनो व्याप्तम् इष्टं हनिशाना अमं हनिशाना सर्वम्